एकादशस्कन्धः अथ सप्तमोऽध्यायः फ्रम् श्लोका 32। ब्राह्मण उवाच सन्ति मे गुरवो राजन् बहवो बुद्ध्युपाश्रिताः यतो बुद्धिमुपादाय मुक्तोऽटामीह तान् शृणु। पृथिवी वायुराकाशम् आपोऽग्निश्चन्द्रमा रविः कपोतो अजगरः सिन्धुः पतंगो मधुकृद्गजः मधुहा हरिणो मीनः पिङ्गळा कुररोर्भकः कुमारी शरकृत् सर्प पूर्णनाभिः सुपेशकृत् एते मे गुरवो राजन् चतुर्विंशतिराश्रिताः शिक्षावृत्तिभिरेतेषाम् अन्वशिक्षमिहात्मनः यतो यद् अनुशिक्षामि यथा मानाहुषात्मज तत्तथा पुरुषव्याघ्रनिबोध कथयामि ते भूतेराक्रम्यमानोऽपि धीरो दैववशानुगैः तद्विद्वान् अचलेन्मार्गादन्वशिक्षं क्षितेर्व्रतम्
शश्वत्परार्थ सर्वेयः परार्थैकान्त संभवः साधुः शिक्षेत भूवृत्तो नग शिष्यः परात्मताम् प्राणवृत्त्यैव सन्तुष्येत् मुनिर्नैवेन्द्रियः प्रियैः ज्ञानं यथा न नश्येत् नावकीर्येत वाङ्मनः विषयेष्वाविशन् योगी नानाधर्मेषु सर्वतः गुणदोषव्यपेतात्मा न विषज्येत वायुवत् पार्थिष्वे विगदेहेषु प्रविष्टस्तद्गुणाश्रयः गुणैर्न युज्यते योगी गन्धैः वायुरिवात्मदृक् अन्तर्हितश्च स्थिरजङ्गमेषु ब्रह्मात्मभावेन समन्वयेन व्याप्ताव्यवच्छेदमसङ्गमात्मनो मुनिर्नभस्त्वं विततस्य भावयेत् तेजोबन्नमयैर्भावैः मेघाध्यैर्वायुनेरितैः न स्पृश्यते नभस्तत्त्वत् कालसृष्टैः गुणैः पुमान्
स्वच्छः प्रकृतितः स्निग्धो माधुर्यस्तीर्थभूर्णाम् मुनिः पुनात्यपामित्रम् ईक्षोपस्पर्शकीर्तनैः तेजस्वी तपसा दीप्तो दुर्दर्शो धरभाजनम् सर्वभक्षोऽपि युक्तात्मा नादत्ते मलमग्निवत् क्वचिच्छन्न क्वचित् स्पष्ट उपास्य श्रेय इच्छताम् भुङ्क्ते सर्वत्र दातॄणां दहन् प्रागुत्तराशुभम् स्वमायया सृष्टमिदं सदसल्लक्षणं विभुः प्रविष्ट ईयते तत्तत् स्वरूपोऽग्निरिवैधसी विसर्गाद्या श्मशानान्त भावादेहस्य नात्मनः कलानाम् इव चन्द्रस्य कालेन व्यक्तवर्त्मना कालेन ह्योघवेगेन भूतानां प्रभवाप्ययौ नित्यौ अपि न दृश्येत आत्मनोऽग्नेर्यथार्चिषाम्
गुणैर्गुणानुपादत्ते यथा कालं विमुञ्चति। न तेषु युज्यते योगी गोभिर्गाम्य इव गोपतिः। बुध्यते स्वेन भेदेन व्यक्तिस्त इव तद्गतः। लक्ष्यते स्थूलमतिभिः आत्मा चावस्थितोऽर्कवत्। नातिस्नेहः प्रसंगो वा कर्तव्य क्वापि केनचित्। कुर्वन् विन्देत सन्तापं कपोतैव दीनधीः। तपोतः कश्चनारण्ये कृतनीडो वनस्पतौ। तपोत्या भार्यया सार्धम् उवास कतिचित् समाः। तपोतो स्नेहगुणित हृदयौ बृहदर्मिणौ। दृष्टिं दृष्ट्याङ्गमङ्गेन बुद्धिं बुद्ध्या बबन्धतुः। शय्यासनाटनस्थान वार्ता क्रीडाशनादिकम्। मिथुनीभूय विश्रब्दौ चेरतुर्वनराजिषु। यं यं वाञ्छति सा राजन् तर्पयन्त्यनुकम्पिता।
तं तं समनयत्कामं कृष्णेनाप्यजितेन्द्रियः कपोति प्रथमं गर्भं गृह्णति काल आगते अंडानि सुषुवे नीडे स्वपत्योः सन्निधौ सति तेषु काले व्यजायन्त रचितावयवा हरेः शक्तिभिर्दुर्विभाव्यादिः कोमलाङ्गतनूरुहाः प्रजापुपुषतुः प्रीतौ दम्पती पुत्रवत्सलौ चिन्वन्तौ कूजितं तासां निर्वृतौ कलभाषितैः तासां पतत्रैः सुस्पर्शैः कूजितैर्मुग्धचेष्टितैः प्रत्युद्गमैरदीनाना पितरो मुदमापतुः देहानुबद्ध हृदयौ अन्योन्यं विष्णुमायया विमोहितौ दीनधियौ शिशून् पुपुषतुः प्रजाः एकदा जग्पतुस्तासामन्नार्थं तौ कुटुम्बिनौ
परितः कानने तस्मिन्नत्तिनो चेरतुश्चिरम् दृष्ट्वा तालुब्धकः कश्चित् यदृच्छातो वनेचरः जगृहे जालमादत्य जरदस्वालयान्तिके कपोतश्च कपोती च प्रजापोषे सदोत्सुकौ ततौ पोषणमादाय स्वनीडमुपजग्मतुः कपोती स्वात्मजान् वीक्ष्य बालकान् जालसंवृतान् तानभ्यदावत् क्रोशन्ति क्रोशतो भृशदुःखिता सा सकृत्स्नेहगुणिता दीनचित्ता जमायया स्वयं चाबध्यदशि चाबद्धान् पश्यन्त्यपस्मृतिः कपोतश्चात्मजान् बद्धान् आत्मनोऽपि अधिकान् प्रियान् भार्यां च आत्मसमां दीनो विललापाति दुःखितः अहो मे पश्यतापायम् अल्पपुण्यस्य दुर्मतेः अतृप्तस्य कृतार्थस्य गृहस्थैर्वर्गिको हतः अनुरूपानुकूला च यस्य मे पतिदेवता
शून्ये गृहे वान् सन्त्यज्य पुत्रैश्वर्याति साधुभिः सोऽहं शून्ये गृहे दीनो मृतदारो मृतः प्रजः जिजीविषे किमर्थं वा विदुरो दुःखजीवितः तान् तथैवावृतान् चिग्भिः मृत्युग्रस्तान् विचेष्टतः स्वयं च कृपणः शिक्षु पश्यन्नपि अबुधोपतत् तं लब्ध्वा लुब्धकक्रूरः कपोतं गृहमेधिनम् कपोतकान् कपूतीं च सिद्धार्थः प्रययौ गृहम् कपोतकान् एवं तं लब्ध्वा लुब्धकक्रूरः कपोतं गृहमेधिनम् कपोतकान् कपोतीं च सिद्धार्थः प्रययौ गृहम् एवं कुटुम्ब्य शान्तात्मा द्वारामः पतत्रिवत् द्वन्द्वारामः पतत्रिवत् पुष्टन् कुटुम्बं कृपणः सानुबन्धो वसीदति यः प्राप्य मानुषं लोकं मुक्तिद्वारमपावृतम् गृहेषु खगवत्सक्तः तमारूढच्युतं विदुः
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे सप्तमोऽध्यायः। श्री हरे नमः श्री हरे नमः श्री हरे नमः गोविंदा गोविंदा